द्वितीय सर्गः सुग्रीवमन्त्रः तौ तु दृष्ट्वा महात्मानौ भ्रातरौ रामलक्ष्मणौ वरायुधधरौ वीरौ सुग्रीवशङ्कितोऽभवत् उद्विग्नहृदयः सर्वाः दिशः समवलोकयन् न व्यतिष्ठत कस्मिंश्चित् देशे वानरपुङ्गवः नैव चक्रे मनस्थाने वीक्षमाणो महाबलौ कपे परमभीतस्य चित्तं व्यवससाधकः चिन्तयित्वा स धर्मात्मा विमृश्य गुरुलाघवं सुग्रीव परमोद्विग्नः सर्वैरनुचरैः सह ततः स सचिवेभ्यस्तु सुग्रीवप्लवगाधिपः शशंस परमोद्विग्नः पश्यंस्तौ रामलक्ष्मणौ एतौ वनमिदं दुर्गं वालिप्रणिहितौ ध्रुवं छद्मनाचीरवसनौ प्रचरन्ता विहागतौ ततः सुग्रीवसचिवाः दृष्ट्वा परमधन्विनौ जग्मुर्गिरितटात् तस्मात् अन्यच्छिखरमुत्तमम् ते क्षिप्रमधिगम्याथ यूथपायूथपर्षभम् हरयो वानरश्रेष्ठम् परिवार्योपतस्थिरे एकमेकायनगताः प्लवमाना गिरेर्गिरिम् प्रकम्पयन्तो वेगेन गिरीणां शिखराण्यपि ततः शाखा मृगा सर्वे प्लवमाना महाबलाः बभञ्जुश्च नगांस्तत्र पुष्पितान् दुर्गसंश्रितान् आप्लवन्तो हरिवराः सर्वतस्तं महागिरिं मृगमार्जारशार्दूलान् त्रासयन्तो ययुस्तदा ततः सुग्रीवसचिवाः पर्वतेन्द्रं समाश्रिताः सङ्गम्य कपिमुख्येन सर्वे प्राञ्जलयः स्थिताः ततस्तं भयसंविघ्नं वालिकिल्बिषशङ्कितम् उवाच हनुमान् वाक्यं सुग्रीवं वाक्यकोविदः सम्भ्रमस्त्यज्यतामेषः सर्वैर्वालिकृते महान् मलयोऽयं गिरिवरः भयं नेहास्ति वालिनः यस्मादुद्विग्नचेतास्त्वं प्रद्रुतो हरिपुङ्गव तं क्रूरदर्शनं क्रूरं नेह पश्यामि वालिनं यस्मात्तव भयं सौम्य पूर्वजात् पापकर्मणः स नेहवाली दुष्टात्मा न ते पश्याम्यहं भयम् अहो शाखा मृगत्वं ते व्यक्तमेव प्लवङ्गम लघुचित्ततयात्मानं न स्थापयसि यो मतौ बुद्धिविज्ञानसम्पन्न इङ्गितैः सर्वमाचर न ह्य बुद्धिं गतो राजा सर्वभूतानि शास्तिः सुग्रीवस्तु शुभं वाक्यं श्रुत्वा सर्वं हनुमतः ततः शुभतरं वाक्यं हनुमन्तमुवाचः दीर्घबाहू विशालाक्षौ शरचापासिधारिणौ कस्य न स्याद्भयं दृष्ट्वा ह्येतौ सुरसुतोपमौ वालिप्रणिहिता वेतौ शङ्खेऽहं पुरुषोत्तमौ राजानो बहुमित्राश्च विश्वासो नात्र हि क्षमः अरयश्च मनुष्येण विज्ञेयाश्चन्न चारिणः विश्वस्तानामविश्वस्ताः रन्ध्रेषु प्रहरन्ति हि कृत्येषु वाली मेधावी राजानो बहुदर्शनाः भवन्ति परहन्तारः ते ज्ञेया प्राकृतैर्नरैः तौ त्वया प्राकृतेनेव
गत्वा ज्ञेयौ प्लवङ्गम इङ्गितानां प्रकारैश्च रूपव्याभाषणेन च लक्षयस्वतयोर्भावं प्रहृष्टमनसौ यदि विश्वासयन् प्रशंसाभिः इङ्गितैश्च पुनः पुनः ममैवाभिमुखं स्थित्वा पृच्छत्वं हरिपुङ्गव प्रयोजनं प्रवेशस्य वनस्यास्य धनुर्धरौ शुद्धात्मानौ यदि त्वेतौ जानीहि त्वं प्लवङ्गम व्याभाषितैर्वा विज्ञेया स्याद्दुष्टा दुष्टता तयोः इत्येव कपिराजेन सन्दिष्टो मारुतात्मजः चकारगमने बुद्धिं यत्र तौ रामलक्ष्मणो तथेति सम्पूज्य वचस्तु तस्य तत् कपे सुभीतस्य दुरासदस्य च महानुभावो हनुमान्ययौ तदा स यत्र रामोति बलश्च लक्ष्मणः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवमन्त्रो नाम द्वितीयः सर्गः।